रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पिनं देव जगत्कारं नित्यम् आविर्भूतं च स्पृष्ट्यादं प्रकृते पुरुषात्परम् एव ध्यायति यो नित्ये स योगी योग्याम्बरः नमो व्रतपतये नमो गणपतये नमो प्रथमपतये नमस्ते लम्बोदराय दन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः येदाथर्वणशीशो यधिशीशाय यो ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्नबाधते स सर्वसुखमेधते स पापात् प्रमुच्यते समाधियानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नश्यति सायं प्रातःप्रयुञ्जानो पापो भवति धर्मार्थकाममोक्षं च विन्दति हीनमथर्वशीर्षाय न देयं यो यदि मोहस्यादि स पापीयान् भवति सहस्रवर्धनातयं काममधीयेते तं तमनेन साधयेः अनेन गणपतिरधिषिञ्चति स वाग्मि भवति चतुर्थमानश्च पञ्चायति एकनित्यावान् भवति गीतधर्मणवाक्यं ब्रह्मजागरणं विद्यातः न विभेति कदाचनेति यो दुर्वाङ्मुदयेदति स विप्रवणोपमो भवति यो लज्जर्यदति स यशवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति स साजनीन्द्रिययजति स सर्वलभते स सर्वलभते अष्टब्राह्मणं सायग्रामी स्वाहा तुल्यवच्चश्री भवति सूर्यग्रह्य महानद्या प्रतिमासन्निधो वा जपत्पासितमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति ये एवं वेदेत्युपनिषदम् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पक्षमार्गभिर्यजत्राः सुरेरञ्जन्विष्णुवन्ते तनुदेवैषं देवहितं यदायु ॐ स्वस्ति नो इन्द्रो वृद्धश्रवाः स्वस्ति नो पूषा विश्ववेदाः स्वस्ति नस्ताक्षरविष्टनेमि स्वस्ति नो बृहस्पति दधातु ॐ शान्ति शान्ति ॐ गौरीगणपतये नमः ॐ पार्वती परमेश्वराभ्यां नमः ओम पार्वती परमेश्वराभ्यां नमः ओम लक्ष्मी नारायणाभ्यां नमः ओम ब्रह्म सावित्रीभ्यां नमः ओम सिद्धिभ्यां नमः ओम गंगणपतये नमः ओम एकदन्ताय नमः ओम लंबोदराय नमः ओम गजाननाय नमः जय गोदावरी सरस्वती नर्मदे सिंधु कावेरी सौभाग्ये हरिद्रा कुंकुम समर्पयामि समीरा समर्पयामि अक्षतं समर्पयामि गन्धपुष्पं ओम गणेशाम्बिका पुष्पं समर्पयामि ओम गणेशाम्बिका देवताभ्यां नमः गन्धपुष्पं समर्पयामि शुद्धोदकस्नानं समर्पयामि तत्त्वायामि वदन्माननस्कराः शास्त्रे यजमानो हविर्भिः हरे मानो वरुणाहे बोधरुच्ये स माम्न आयुः प्रमोषिः आस्मिन् प्रदेशे वरुणं साङ्गसपरिवारं सायुधं सशक्तिर्गमा अवायामेः ॐ भूर्भुवस्वः वरुणो भूः इह इह तिष्ठ स्थापयामि पूजामि मम गृहाणाम् अभोपतये वरुणाय नमः ओम अभोपतये वरुणाय नमः ओम कलशस्य मुखे विष्णु कंठे रुद्रसमाधिताः मूले ध्वजस्य स्थितो ब्रह्मः मते मातृगणस्कृताः उच्यते सागराः सर्वे सप्तदिपा वसुन्धराः ऋग्वेद यजुर्वेद सामवेदो अथर्वणः अंगचे सहिता सर्वे कलशतु समाश्रिताः अत्र गायत्री सावित्री शान्ति पुष्टिकरी तथाः आयान्ति देवपूज्यार्थ दुरितक्षयकारकाः गंगे च यमुने चैव गोदावरी सरस्वती जलेस्मिन् सन्निधि गुरुः समुद्र सरिता तीर्थानि जलदानन्द आयान्तु मम पूज्या शान्त्यार्थ दुरितक्षयकारकाः
ओम वरुणादेवाय देवताभ्यो नमः स्नानार्थं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः पादयोपाद्यं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः हस्ताभ्यं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः स्नानीयं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः स्नानान्त्यमनीयं जलं समर्पयामि हरि ओम वरुणादेवाय देवताभ्यो नमः पंचामृतस्नानं समर्पयामि हरि ओम वरुणादेवाय देवताभ्यो नमः गन्धोदकस्नानं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः शुद्धोदकस्नानं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः शुद्धोदकस्नानं त्याज्यमनीयं जलं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः वस्त्रं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः आचमनीयं वस्त्रं जलं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः यज्ञोपवीतं समर्पयामि हरि ओम श्रीमन्महागणपति देवता यज्ञपवित्रं समर्पयामि यज्ञपवित्रं समर्पयामि श्रीमन्महागणपति देवता यज्ञपवित्रं समर्पयामि आचमनीयं शुद्धोदकजलं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः उपसरसमर्चमनीयं जलं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः चन्दनं समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः अक्षतां समर्पयामि ओम वरुणादेवाय देवताभ्यो नमः पुष्पं समर्पयामि ओम